श्रीशनैश्चरस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः। रक्षामेतां पठे नित्यं शरीरनाम बलैर्युताम्। सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः। सरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटिराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरिस्तस्तथा। शशिमुरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राजभोगराजदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। पूर्वकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिर्रुक्षदयिता त्रयोदशी तिथिप्रियः। तिथियात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जयचनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौर्यच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठे मृत्यु भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थिरवापि गोचरे कुरराशिगे। दशासु च गते सौरो तदा स्तवमिमं पठेत्। पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः। विधाय लोहप्रतिमां नरो दुःखादिमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयादिमुच्येत् बद्धो मुच्येत् बन्धनात्। रोगी रोगादिमुच्येत् नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निस्मय पार्थस्य प्रत्यक्षो भूत शनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवृतकः पातु
भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम बलैर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः सनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठे निभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटिराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसंसृर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैरिस्तस्तथा शशिमुरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभोगराजदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः पूर्वकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथियात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जयचनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठे मृत्यु भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे कुरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निष्मय पार्थस्य प्रत्यक्षो भूतशनश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकार स्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षोदृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम बलैर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो
दुर्निरीक्ष्यो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटिराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसंसृर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैरिस्तस्तथा शशिमुरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभोगराजदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः पूर्वकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथियात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जयचनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठे मृत्यु भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे कुरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निष्मय पार्थस्य प्रत्यक्षो भूतशनश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकार स्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं शनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटिराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसंसृर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः ग्रहराजः कराली च
सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहु कृतान्तो नैरिस्तस्तथा शशिमुरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभोगराजिदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः पूर्वकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथियात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जयचनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठे मृत्यु भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे कुरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निष्मय पार्थस्य प्रत्यक्षो भूतशनश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं शनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखे पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटिराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसंसृर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहु कृतान्तो नैरिस्तस्तथा शशिमुरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभोगराजिदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः पूर्वकर्म विधाता च
सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथियात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जयचनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठे मृत्यु भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे कुरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निष्मय पार्थस्य प्रत्यक्षो भूतशनश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा इति श्री शनिस्तवराजः सम्पूर्णम्। ॐ शनैश्चराय नमः।